सर्वेषां पुनरपि स्वागतम्। इतः पूर्वं गते पाठे वयं शाब्दबोधस्य कार्यकारणभावं दृष्टवन्तः। तत्र शाब्दबोधे कथं कार्यकारणभावः सम्पद्यते इति कृत्वा शाब्दबोधे वृत्तिज्ञानं हेतुः इति अस्माभिः प्रतिज्ञातं। तर्हि का नाम सा वृत्तिः इति चेत् पदपदार्थयोः सम्बन्धविशेषः एव वृत्तिः इत्युच्यते। सा च वृत्तिः अस्मिन् शास्त्रे त्रिधा उक्ता वर्तते, शक्तिः, लक्षणा, व्यञ्जना इति। तासां वृत्तीनां विषये अद्य वयम् अस्मिन् पाठ्यक्रमे वयम् अद्य विचारयामः। मङ्गलाचरणं शक्तिनिरूपणम् इत्याख्यम् अस्मिन् पाठ्यक्रमे तृतीयेऽस्मिन् व्याख्याने वृत्तेः त्रैविध्यविषये तत्र तिसृषु वृत्तिषु प्रथमा या वृत्तिः शक्तिः इति, तद्विषये नैयायिकानां कः आशयः, तत्र वैयाकरणाः किं वदन्ति इति एतान् विषयान् अद्य वयं विमृशामः। तत्र प्रधानतया अस्मिन् व्याख्याने नैयायिकोक्तशक्तिपदार्थः, इच्छायाः शक्तिरूपसम्बन्धत्व अभावः, मंजूषाकारमते शक्तिस्वरूपं, संबंधः शक्तेः उपकारकः, पदे वाक्ये च शक्तिः, शब्दार्थयोः तादात्म्यम् इति एतान् विषयान् आश्रित्य वयम् अद्य विमृशामः। तत्र शक्तिविषये नैयायिकाः किम् आमनन्ति इति चेत्, अस्मात् शब्दात् अयमर्थो बोद्धव्यः इत्याकारा, इदं पदम् इमम् अर्थं बोधयतु इत्याकारा वा ईश्वरेच्छा शक्तिः इति वदन्ति नैयायिकाः। नाम घटादिशब्दात् शाब्दबोधः घटाद्यर्थकः, तथैव घटमर्थं बोधयितुं घटशब्दः समर्थः इति। एवम् अस्मात् शब्दात् अयम् अर्थः बोद्धव्यः अथवा इदं पदम् इमम् अर्थं बोधयतु इति ईश्वरेच्छा एव शक्तिः भवति इति नैयायिकानाम् आशयः। किमर्थम् इत्थं ते ब्रुवन्ति इति चेत्, लाघवात् तथा तेषाम् आशयः। यतो हि मानुषिकी या इच्छा सा तत्तद् मनुष्यभेदेन इच्छायाः बाहुल्यात् तत्र गौरवम् आपद्यते इति कृत्वा, ईश्वरेच्छा खलु एक एव भवति इति कृत्वा लाघवात् ईश्वरेच्छा एव शक्तिः भवति इति तेषाम् आशयः। इत्थञ्च अस्मात् शब्दात् अयमर्थो बोद्धव्यः अथवा इदं पदम् इमम् अर्थं बोधयतु इत्याकारा या ईश्वरेच्छा सा एव शक्तिः इति नैयायिकानाम् आशयः। सा च ईश्वरेच्छारूपा शक्तिः एव सम्बन्धः, संकेतः, सम्बन्धः इति तेषाम् आशयः। अर्थात् ईश्वरेच्छा एव शक्तिः, सा च शक्तिरेव सम्बन्धः, पदपदार्थयोः मध्ये सा च शक्तिरेव सम्बन्धः इति वदन्ति। तर्हि इदानीं शक्तेः यद्यपि विषयत्वलक्षणः सम्बन्धः शक्तिरेव सम्बन्धः इति कृत्वा, स च सम्बन्धः पदेपि भवति, अर्थेपि भवति, शाब्दबोधेपि भवति इति यद्यपि एवम् आशयः, तथापि बोधनिष्ठजन्यतानिरूपितजनकतावत्वेन शक्तिविषयकं वाचकत्वं तु पदे एव तिष्ठति, अर्थात् शब्दे एव तिष्ठति। किंच पदजन्यबोधविषयत्वेन शक्तिविषयः वाच्यः यः अर्थः सः अर्थे तिष्ठति इति तेषाम् आशयः। यद्यपि विषयतासम्बन्धेन पदे, अर्थे, शाब्दबोधे सर्वत्रापि सम्बन्धः भवति, तथापि अत्र वाचकत्वेन पदमेव उपतिष्ठते, वाच्यत्वेन च अर्थः उपतिष्ठते इति तेषाम् आशयः। परन्तु एवं व्याख्याने कश्चन क्लेशः जायते इति वैयाकरणाः तत्र आक्षिपन्ति। किमिति चेत्, इच्छा सम्बन्धः भवितुं नार्हति। यतो हि सम्बन्धः सम्बन्धिनः आश्रयता नियामकत्वं भवेत्। परन्तु अत्र इच्छा यदि सम्बन्धः, तर्हि अत्र सम्बन्धिनो पदपदार्थौ तयोः आश्रयता नियामकत्वं न भवति। अर्थात् इच्छा पदे
अथवा अर्थे न तिष्ठति, पदम् आश्रित्य न तिष्ठति, अर्थमाश्रित्य इच्छा न तिष्ठति इति कृत्वा सम्बन्धिनोः आश्रयता नियामकत्व अभावेन इच्छायाः सम्बन्धत्व अभावात् तस्याः इच्छायाः शक्तिकल्पनं तु नोचितम् इति वैयाकरणाः आक्षिपन्ते। किंच संबंधो हि संबंधिद्वयभिन्नत्वे सति द्विष्टत्वे चति आश्रयतया विशिष्टबुद्धि नियामकः स्यात्। यः संबंधः भवति उभयत्रापि संबंधिनो संबंधद्वयेपि तिष्ठति, संबंधः संबंधद्वयेपि तिष्ठति। यथा राज्ञः पुरुषः इति उच्यते, तत्र स्वस्वामी भावादिरूपः यः संबंधः स संबंधः राज्ञी अपि तिष्ठति, पुरुषेपि तिष्ठति। एवं च सर्वत्रापि संबंधः संबंधिनी उभयत्र संबंधिनी तिष्ठति। अत्र इच्छा यदि संबंधः स्यात् तर्हि इच्छा न पदे तिष्ठति न वा अर्थे तिष्ठति इति वक्तुं शक्यते। इति कृत्वा इच्छा न संबंधः इति। यथा उदाहरणतया वयम् इत्थं वक्तुं शक्नुमः, घटवद्भूतलम्। अत्र घटवद्भूतलम् इत्यत्र घटभूतलयोः यः संयोगरूपः सम्बन्धः स च सम्बन्धः घटेपि अस्ति भूतलेपि अस्ति। एवं च संयोगः घटभिन्नः भूतलभिन्नः सन् घटेपि तिष्ठति भूतलेपि तिष्ठति। सम्बन्धश्च इत्थमेव स्यात्, उभयत्रापि सम्बन्धः तिष्ठेत्, उभयापेक्षया च भिन्नः स्यात्। अत्र तु यदि ईश्वरेच्छा शक्तिः सा एव सम्बन्धः इति उच्यते, तर्हि इदानीं सम्बन्धः पदे अर्थे वा न तिष्ठति इति कृत्वा इच्छायाः सम्बन्धत्वं वक्तुं न शक्यते। अतः तस्याः शक्तित्वमपि कल्पनं नोचितम् इति उच्यते। तदेव मूले एव नागेशः वदति, अत्र संयोगरूपः सम्बन्धः, अत्र नाम घटवद्भूतलम् इत्यत्र संयोगरूपः यः सम्बन्धः सम्बन्धिभ्यां भिन्नः द्विष्टः घटनिरूपितसंयोगाश्रयो भूतलम् इति। अत्र नात्र तथा घटशब्दः इच्छावान् तदर्थो वा इच्छावान् इति। अतः इच्छा पदे न तिष्ठति अथवा अर्थे न तिष्ठति, यतो हि इच्छा चेतने एव तिष्ठति। पदस्य न चेतनत्वं न वा अर्थस्य चेतनत्वम् इति कृत्वा तस्य सम्बन्धत्वकल्पनं तु नोचितम् इति इत्थम् आक्षिपन्ति। तर्हि वैयाकरणानां निकाये शक्तिस्वरूपं किं, का नाम शक्तिः इति चेत् पदपदार्थयोः सम्बन्धान्तरमेव शक्तिः वाच्यवाचकभाव अपरपर्याया इति नागेशः परमलघुमञ्जूषा ग्रन्थे वदति। पदपदार्थयोः मध्ये काचित् भिन्ना एव शक्तिः, सा च शक्ति वाच्यवाचकभाव, अर्थात् पदे अर्थे च वाच्यवाचकभावरूपकः सम्बन्धः तिष्ठति। अर्थात् पदं वाचकं भवति, अर्थश्च वाच्यः भवति। एवं च पदे अर्थे च वाच्यवाचकरूप कश्चन सम्बन्धः भवति। स एव सम्बन्धः अत्र शक्तिपदेन उच्यते इति उच्यते। एवं च वैयाकरणानां सिद्धान्ते तावत् पदपदार्थयोः वाच्यवाचकभावरूपा शक्ति भवति इति वैयाकरणानाम् आशयः। तस्याः शक्तेः ग्राहकं तु इतरेतराध्यासमूलकं तादात्म्यं, यतो हि वैयाकरणानां निकाये शब्दार्थयोः अथवा पदार्थयोः तादात्म्यसम्बन्धः अस्ति। तादात्म्यस्य स्वरूपम् अग्रे वयं विमृशामः। एवं च पदार्थयोः तादात्म्यम् अस्ति। तादात्म्यं नाम तद्भिन्नत्वे सति तत् अभेदेन प्रतीयमानत्वं तादात्म्यम् इति। एवं च पदपदार्थयोः तादात्म्यम् अस्ति इति कृत्वा तस्याः शक्तेः ग्राहकं तादात्म्यं भवति। तत् तादात्म्यमेव सम्बन्धः इति वैयाकरणानाम् आशयः। एवं च वैयाकरणानां निकाये पदपदार्थयोः वाच्यवाचकरूपा शक्तिः भवति, तस्याः शक्तेः ग्राहकं च तादात्म्यं भवति, तच्च तादात्म्यं सम्बन्धः एव इति उच्यते। इदानीं सम्बन्धः शक्तेः उपकारकः भवति। वस्तुतः शक्तेः उपकारकः भवति। तत्र भर्तृहरिः इत्थं वदति, उपकारः स यत्रास्ति
धर्मस्तत्रानुगम्यते शक्तीनाम् अप्यसौ शक्तिर्गुणानाम् अप्यसौ गुणः इति भर्तृहरिः इत्थं वदति। यत् उपकारः नाम उपकार्य उपकारकयोः बोधशक्त्योः उपकारकस्वभावः सम्बन्धः यत्र अस्ति नाम सम्बन्धः पदे अर्थे च यत्र अस्ति तत्र धर्मः शक्तिरूपः कार्यं दृष्ट्वा अनुमीयते। असौ सम्बन्धः अर्थात् पदपदार्थयोः मध्ये यः सम्बन्धः अस्ति स च सम्बन्धः शक्तीनामपि कार्यजनने उपकारकं भवति इति तत्र वाक्यपदीयस्य टीकाकारः हेलाराजोपि सम्बन्धस्य शक्तीनामप्यसौ शक्तिः इति इत्यस्य इत्थं विवरणं हेलाराजः वदति यत् शक्तीनामपि कार्यजनने उपकारको गुणानामपि द्रव्याश्रितत्वनियामकः इति हेलाराजः इत्थं वदति। सा च शक्तिः सा पदपदार्थयोः वाच्यवाचकरूपाया शक्तिः सा च शक्तिः पदे वाक्ये उभयत्रापि तिष्ठति। स सम्बन्धः पदे वाक्ये च तत्र न्यायभाष्यकाराणामपि आशयम् इत्थम् उद्धरति नागेशः। समयज्ञानार्थं चेदं पदलक्षणायाः वाचो अन्वाख्यानं व्याकरणं वाक्यलक्षणायाः वाचो अर्थलक्षणम् इति अनेन पदेष्वेव वाक्येष्वपि ईश्वरसमय इति स्पष्टमेव उक्तम्। अर्थात् तत्र न्यायभाष्यकारः इत्थं वदति शक्तिः यथा पदे तिष्ठति तथैव वाक्येपि तिष्ठति इति कृत्वा पदपदार्थयोः वाच्यवाचकरूपाया शक्तिः सा शक्ति पदे तथैव वाक्ये च तिष्ठति। तस्य संकेतः तस्याः शक्तेः संकेतः कथं संकेतस्य स्वरूपं किम् इति चेत् वैयाकरणनिकाये संकेतस्वरूपम् इत्थम् उच्यते। तत्र पातञ्जलभाष्ये एव उच्यते संकेतस्तु पदपदार्थयोः इतरेतराध्यासरूपः स्मृत्यात्मकः योऽयं शब्दः स्वर्थः यो अर्थः स शब्दः इति उच्यते। अर्थात् इतरेतरा रूप अध्यासरूपः स्मृत्यात्मकः भवति नाम अन्यस्मिन् अन्यस्य अध्यासरूपः अर्थात् यः शब्दः सैव अर्थरूपेण प्रतिभासते यः अर्थः सैव शब्दरूपेण प्रतिभासते। एवं च अध्यासो नाम अन्यस्मिन् अन्यवत् आरोपः यः सः अध्यासः। एवं च शब्दे अर्थवत् भानम् अथवा अर्थे शब्दवत् भानम् अयमेव अध्यासरूपः रूपं तादात्म्यं पदपदार्थयोः भवति इति कृत्वा पातञ्जलभाष्ये तावत् संकेतस्य स्वरूपम् इत्थम् उच्यते संकेतस्तु पदपदार्थयोः इतरेतराध्यासरूपः स्मृत्यात्मकः योऽयं शब्दः सः अर्थः यो अर्थः स एव शब्दः इति शब्दार्थयोः तादात्म्यम् अंगीकुर्वन्ति। अर्थात् शब्द एव अर्थः अर्थ एव शब्दः इति वैयाकरणानां सिद्धान्तः। शब्दार्थयोः तादात्म्यम् अस्ति इत्यत्र प्रमाणं किम् इति चेत् तत्र नैकविधं प्रमाणं तत्र प्रदर्शयन्ति आचार्याः। शब्दार्थयोः तादात्म्यादेव श्लोकम् अशृणोत् अथ अर्थं शृणोति इति एवं व्यवहारः दृश्यते। श्लोकम् अशृणोत् श्लोकं श्रुतवान् इत्यर्थः। श्लोकं नाम शब्दं श्रुतवान्। शब्दस्य श्रवणं तु सम्पद्यते एव। शब्दः नाम ध्वनिः। ध्वनेः श्रवणं तु सम्पद्यते एव परन्तु अथ अर्थं शृणोति। आदौ श्लोकं श्रुतवान् ततः अर्थं शृणोति इति कथनेन शब्दस्य ध्वनेः यथा श्रवणं भवति तथैव अर्थस्यापि श्रवणं भवति इति कथनेन एतद् ज्ञायते यः अर्थः सैव शब्दरूपः यः शब्दः सैव अर्थरूपः। एवं च इदम् उदाहरणं तत्र शब्दार्थयोः तादात्म्यज्ञापकं भवति। किञ्च ओम् इत्येकाक्षरं ब्रह्म इति इदम् अपरमपि उदाहरणं शब्दार्थयोः तादात्म्यविषये उच्यते। ओम् इति एकाक्षरम् अक्षरम् एव ब्रह्म कथं भवति? अक्षर नाम वर्णविन्यासः लेखनप्रकारः तस्य ब्रह्मवाचकत्वं कथं सम्पद्यते इति चेत् ओम् इति रूपेण यः अर्थः प्रतिभासते स एव ब्रह्म इति उच्यते। एवं च अक्षरस्यापि वर्णस्यापि ओम् इति वर्णस्यापि ब्रह्मत्वं परिकल्पितं
इति अनेन उदाहरणेन एतदपि स्पष्टं भवति यत् शब्दस्य शब्द अर्थरूपेण प्रतिभासते, अर्थश्च शब्दरूपेण प्रतिभासते। एवं च उभयोः इतरेतरा अध्यासरूपः सम्बन्धः भवति। अर्थात् यः शब्दः स एव अर्थः, यः अर्थः स एव शब्दः इति। अपरमपि उदाहरणं वृद्धिरादेः इति सूत्रे भाष्ये उच्यते, रामेति द्व्यक्षरं नाम मानभङ्गः पिनाकिनः इति। राम इति अक्षरद्वयं पिनाकिनः मानभङ्गं करोति इति। अक्षरं कथं मानभङ्गस्य कारणं भवितुमर्हति इति चेत्, राम इति अक्षरेण यः अर्थः निर्गलति स अर्थः नाम सः व्यक्तिविशेषः, सः पुरुषविशेषः, स पुरुष एव विशेष एव पिनाकिनः मानभङ्गे कारणं भवति। कथमुच्यते शास्त्रकारेण इत्युक्ते, राम इति अक्षरद्वयं, राम इति अक्षरं श्रुत्वा तस्य अक्षरश्रवणेन तस्य अर्थस्य कल्पनं कृत्वा, व्यक्तिविशेषस्य कल्पनं कृत्वा पिनाकिनः मानभङ्गत्वं सम्पद्यते इति कृत्वा अक्षरमेव मानभङ्गे कारणम् इति उच्यते। इत्थञ्च यः शब्दः सः अर्थरूपेण अत्र प्रतिभासते, यश्च अर्थः स एव शब्दरूपेण प्रतिभासते। एतद् वृद्धिरादेः इति सूत्रे शक्तिग्राहकश्रुतिस्मृतिविषये सामानाधिकरण्येन प्रयोगश्च इति उक्त्वा भाष्यकारः शब्दार्थयोः तादात्म्यम् इत्थं विवृणोति। तर्हि तादात्म्यं नाम किम्? एतावता तादात्म्यम् इति उच्यते। तादात्म्यं नाम किम् इति चेत्, तद्भिन्नत्वे सति तद् अभेदेन प्रतीयमानत्वम् अथवा भेदाभेदसमन्वितम्। अर्थात् तादात्म्यं वैयाकरणानां निकाये तावत् तादात्म्यं नाम भेद अभेद उभयमपि भवति। अर्थात् अभेदस्तु प्रातिभासिक एव, भेदस्तु नित्यः एव, अभेदः केवलं प्रातिभासिक एव भवति। भेदसहिष्णुः अभेदः इति उच्यते। भेदसहिष्णुः अभेदः, अभेदोऽपि भेदतया अवगम्यते इति उच्यते। नैयायिकानां निकायेन तावत् तादात्म्यं नाम सर्वथा अभेद एव, परन्तु वैयाकरणानां निकाये भेदाभेदसमन्वितम् इत्युच्यते। अर्थात् भेदसहिष्णुः अभेदः, अभेदः यद्यपि अस्ति तथापि तत्र भिन्नत्वमपि कल्प्यते। अतः लक्षणम् इत्थम् उक्तं, तद्भिन्नत्वे सति तद् अभेदेन प्रतीयमानत्वं तादात्म्यम् इति उच्यते। इत्थञ्च वैयाकरणानां निकाये शब्दार्थयोः तादात्म्यम् अङ्गीक्रियते। शक्तेः ग्राहकं तादात्म्यं भवति, स एव सम्बन्धः, तादात्म्य एव सम्बन्धः भवति। इतः पूर्वं नैयायिकाः तावत् पदपदार्थयोः पदे अर्थे कीदृशी शक्तिः इति चेत्, तत्र ईश्वरेच्छा शक्तिः इति नैयायिकैः उच्यते। अस्मात् शब्दात् अयमर्थः बोधव्यः, इदं पदम् इमम् अर्थं बोधयतु इति एवं रूपेण ईश्वरेच्छा शक्तिः भवति इति नैयायिकाः यदामनन्ति, तद् वैयाकरणैः नाङ्गीक्रियते। किमर्थम् इति चेत्, ईश्वरेच्छायाः शक्तित्व अङ्गीकारे नैयायिकाः लाघवम् इति मन्वते। लाघवं कीदृशं लाघवम् इति चेत्, ईश्वरेच्छा तावत् एकैव भवति, मानुषिकी इच्छा तावत् बह्व्यः भवन्ति इति कृत्वा मानुषिकी इच्छायाः शक्तित्वस्वीकारे गौरवम् आपद्येत इति कृत्वा तत्र ईश्वरेच्छा एव शक्तिः भवति। अयं शब्दः अनेन शब्देन अयमर्थः बोद्धव्यः, अस्मात् पदात् अयमर्थः बोधव्यः इति आकाराया ईश्वरेच्छा सा एव शक्तिः भवति। सा शक्तिरेव सम्बन्धः पदपदार्थयोः इति नैयायिकैः यद् इतः पूर्वम् उक्तं, तद्विषये केचन क्लेशाः, काश्चन समस्याः अत्र अस्माभिः दृश्यन्ते। यतोहि सम्बन्धः सर्वदा सम्बन्धिनि आश्रयतया तिष्ठति। सम्बन्धः सम्बन्धिनि आश्रयतया तिष्ठति। यथा घटवद्भूतलम् इति चेत् संयोगरूपः यः सम्बन्धः, स सम्बन्धः घटेपि भवति, भूतलेपि भवति। एवं च सम्बन्धिभिन्नत्वे सति द्विष्ठः भवति, अर्थात् उभयसम्बन्धिनि सम्बन्धः तिष्ठति। परन्तु इच्छायाः यदि सम्बन्धत्वम् अङ्गीक्रियते तर्हि इच्छा न पदे तिष्ठति न वा अर्थे तिष्ठति। यतोहि इच्छा तु चेतननिष्ठः धर्मः,
स च चैतन्य पदार्थे एव तिष्ठति, पदस्य न चेतनत्वम् अथवा अर्थस्य वा न चेतनत्वम् इति कृत्वा तस्य सम्बन्धत्वं वक्तुं न शक्यते इति कृत्वा तेषां तावत् ईश्वरेच्छायाः शक्तित्वं कल्पयितुं न शक्यते। तर्हि शक्तिपदार्थः कः इति वैयाकरणानां निकाये यदा जिज्ञास्यते तदानीं वैयाकरणाः ब्रुवन्ति यत् पदपदार्थयोः वाच्यवाचकरूपभाव रूपा या शक्ति या यः सम्बन्धः स सम्बन्धः एव अत्र शक्तिः इति। अर्थात् पदे वाचकत्वम् अर्थे च वाच्यत्वम् इति वाच्यवाचकरूपकः यः सम्बन्धः स सम्बन्धः एव अत्र शक्तिपदेन उच्यते। नैयायिकों ने जो ईश्वरेच्छा रूपक शक्ति को अंगीकार किया है, क्योंकि ईश्वरेच्छा शक्ति कहने से ये तात्पर्य होता है ईश्वरेच्छा एक है और मानुषिकी जो इच्छा है वो अनेक है। अनेक होने के कारण गौरव दोष हो सकता है, इसलिए ईश्वरेच्छा पद पदार्थ में ईश्वरेच्छा इदम पदम अमुमर्थम बोधयेत, अयम शब्दः अमुमर्थम बोधयेत इति, ऐसा जो ईश्वर की इच्छा है, ये ईश्वर इच्छा ही शक्ति है, ऐसा न्यायिकों का कहना है, और वही शक्ति ही संबंध है, ऐसा उनका कहना है। पर उनके इस कथन में समस्या ये है कि शक्ति जो संबंध है वो इच्छा में नहीं रह सकती, क्योंकि संबंध जो है दोनों से भिन्न होते हुए, दोनों संबंधियों से भिन्न होते हुए, दोनों से अलग होते हुए दोनों में रहता है। इच्छा ऐसी बात नहीं, इच्छा ना पद में रहता है और ना अर्थ में रहता है, क्योंकि इच्छा जो है वो चेतननिष्ठ धर्म है और पद और अर्थ जो है वो चेतननिष्ठ नहीं होने के कारण उसका संबंधत्व कल्पना भी ठीक नहीं है। इसलिए इच्छा को हम संबंध नहीं कह सकते। अगर संबंध नहीं कह सकते तो फिर उसका शक्तित्व कल्पना भी ठीक नहीं है। इसलिए वैयाकरणों ने इसके बारे में एक समाधान दिया कि पद और अर्थ में वाच्यवाचक रूपक जो संबंध है, वाच्यवाचक रूपक जो संबंध है, वो संबंध ही शक्ति है। अर्थात पद में वाचकत्व है और अर्थ में जो है वाच्यत्व है। इस प्रकार से पद और अर्थ में वाच्यवाचक रूपक संबंध है, वो संबंध ही शक्ति है, और उस संबंध का ग्राहक जो है तादात्म्य है। तादात्म्य नामक पद और अर्थ में ये संबंध रहता है, वही उस संबंध का ग्राहक है। तो तादात्म्य क्या है, ऐसी जब जिज्ञासा होती है तो तादात्म्य के विषय में बोला जाता है। इससे पहले हमने चर्चा किया था कि शक्तेः ग्राहकम बोधकम इतरेतराध्यासमूलकम तादात्म्यम तदेव संबंधः इति। तादात्म्य का मतलब होता है जो दोनों से भिन्न होते हुए भी, भिन्नत्वे सति तद अभेदेन प्रतीयमानत्वम, वो भिन्न होते हुए भी अभेद जैसा दिखना। यही शब्द और अर्थ यद्यपि अलग अलग लगते हैं तथापि वस्तुतः वो दोनों अलग नहीं हैं। इस प्रकार से अभेद का बोध होना यही तादात्म्य है, यही संबंध है, ऐसा वैयाकरणों का कहना है। जैसे कहते हैं कि दीपादिगत प्रकाशकत्व शक्तौ अपि आलोक विषय संबंधे सत्येव वस्तु प्रकाशकत्व नान्यथा इति दृष्टत्वात्। जैसे दीप में प्रकाशकत्व शक्ति यद्यपि है, तथापि जब वस्तु के साथ उस आलोक का संबंध होता है तब जाके वो वस्तु को प्रकाशित कर पाता है। वैसे ही तादात्म्य यद्यपि जो शक्ति है, वाच्यवाचक रूपक शक्ति है, वो दोनों में रहते हुए, दोनों का संबंध परिकल्पना करते हुए उनका वाच्य अर्थ का प्रकाशक होता है पद। और इसी तादात्म्य को ही, इस संबंध को ही उपकार के रूप में भर्तृहरि कहते हैं कि उपकारः स यत्रास्ति धर्मस्तत्रानुगम्यते शक्तीनाम अप्यसी असौ शक्ति गुणानाम अप्यसौ गुणः इति। अर्थात उपकार्य और उपकारक में जो संबंध है वो संबंध ही वो शक्ति से भी ऊपर है। वो शक्ति का तो बोधक है ही, जो संबंध है वो तो शक्ति का बोधक है ही, तो वो शक्ति का भी शक्ति है। शक्तिनाम अपि असौ शक्ति गुणानाम अपि असौ गुणः।
तो ये जो संबंध है पद और पदार्थ के बीच में, तादात्म्य रूपक जो संबंध है, वो संबंध यहाँ शक्ति का बोधक है, ऐसा वैयाकरणों का कहना है। और वैयाकरण जो है शक्ति पद में और वाक्य में दोनों में शक्ति का अंगीकार करते हैं। उसमें न्याय भाष्यकार का ये मत भी वहाँ नागेश ने उद्धरण दिया है परमलघु मंजूषा में। समय ज्ञानार्थम चेदम पदलक्षणायाः वाचो अन्वाख्यानम व्याकरणम वाक्यलक्षणायाः वाचो अर्थलक्षणम इति अनेन पदेष्विव वाक्येष्वपि ईश्वर समय इति स्पष्टमेव उक्तम। ऐसा न्याय भाष्यकार भी पद में और वाक्य में दोनों में शक्ति का अंगीकार करते हैं। और वो जो संबंध है और संकेत का स्वरूप पातंजल भाष्य में इस प्रकार से बताया गया कि पद पदार्थयोः इतरेतराध्यास रूपः योयम शब्दः सह अर्थः यह अर्थः सैव शब्दः, ऐसा बताया गया है। और ये तादात्म्य होने के कारण, पद और पदार्थ में तादात्म्य होने के कारण लौकिक व्यवहार में ये प्रयोग देखने को मिलता है कि ये इन्होंने श्लोक सुना, अब ये इसका अर्थ भी सुनेगा। श्लोक का मतलब है ध्वनि, शब्द, शब्द को सुना। श्रवण जो है शब्द का होना, ध्वनि का होना, फिर अर्थ का भी सुनने, श्रावण प्रत्यक्ष कैसे हो सकता है? तो अर्थ में शब्दत्व कल्पना करके ऐसा व्यवहार लोग में भी देखा जाता है कि श्लोकम अयम अश्रुणोत इदानीम अर्थम श्रुणोति, अर्थात श्रवण जो है श्लोक का, शब्द का भी हो रहा है और अर्थ का भी हो रहा है। क्योंकि शब्द और अर्थ में कोई भेद नहीं है, इसलिए श्रवण जैसे शब्द का होता है वैसे अर्थ का भी होता है। इसलिए ओम इत्येकाक्षरम ब्रह्म इत्यादि कह के, ओम ये एक अक्षर ही ब्रह्म है, तो अक्षर कैसे ब्रह्म हो सकता है? तो वर्ण प्रतिपादक जो अर्थ है, उस वर्ण से प्रतिपादित जो अर्थ है वही ब्रह्म है। पर शब्द में भी अर्थ का आरोप करके वहां अक्षर को ही ब्रह्म का स्वरूप बताया गया है। ऐसे ही वृद्धिरादेश सूत्र में रामेति द्वक्षरम नाम मानभंग पिनाकिनः, ऐसा कह के राम ऐसा दो अक्षर ही पिनाकी का जो है मानभंग कर देता है। तो मानभंग अक्षर कैसे कर सकता है? मानभंग अक्षर कैसे कर सकता है? पर अक्षर में, उस वर्ण में अर्थ का आरोप करके ऐसा व्यवहार वृद्धिरादि इत्यादि सूत्रों में भाष्यकार ने कहा है। तो इस प्रकार से पद और अर्थ में तादात्म्य रूपक संबंध रहता है। और तादात्म्य का जो लक्षण है वैयाकरणों के संप्रदाय में, वो है तद भिन्नत्वे सति तद अभेदेन प्रतीयमानत्वम। नैयायिकों के मत में अभेद, तादात्म्य का मतलब अभेद ही होता है, पर वैयाकरणों के मत में भिन्न होते हुए भी अभिन्न है, ऐसा भेदाभेद समन्वितम ऐसा कहते हैं। तो इस प्रकार से शक्ति का जो स्वरूप नैयायिकों ने कहा, उसके ऊपर समस्या को दिखाते हुए वैयाकरणों ने शक्ति का स्वरूप इस प्रकार से समर्थन किया है, जिसको नागेश भट्ट ने परमलघु मंजूषा में अति सरल भाषा में उदाहरणों के साथ प्रतिपादन किया है। शक्ति के स्वरूप के विषय में इतना ही। धन्यवाद।